प्रधानमंत्री नरेंद्र मोदी ऑस्ट्रेलियायाः प्रधानमंत्री स्कॉट मॉरिसन च अद्य द्वितीये भारत ऑस्ट्रेलिया प्रातिभासिक शिखर सम्मेलने सहभागं करिष्यतः। अत्र पारस्परिक हिताय क्षेत्रीयेषु अन्ताराष्ट्रियेषु च विषयेषु विचाराणां चर्चा। विदेश मंत्री डॉक्टर सुब्रमण्यम जयशंकरः नवदिल्ल्याम् ऑस्ट्रिया देशस्य विदेशमन्त्रिणा अलेक्जेंडर सालेनबर्गेण सह अभाषत। उभयोः मन्त्रिणोः मध्ये द्विपाक्षिकान् सम्बन्धान् भूयः अपि सुदृढान् कर्तुं विस्तरतः विचारणा जाता। विधानसभा निर्वाचनेषु विजयानन्तरम् अद्य भाजपा दलेन उत्तराखण्ड गोवा राज्ययोः विधायक दलीयम् उपवेशनम् आकारयति। अत्र उभयोः राज्ययोः मुख्यमन्त्रिणोः नामोद्घोषणा भविष्यति। उत्तराखण्डे रक्षामन्त्री राजनाथ सिंहः मीनाक्षी लेखी पर्यवेक्षकत्वेन स्थास्यतः। गोवायां केन्द्रीयमन्त्री नरेन्द्र सिंह तोमरः एल मुरुगनः च पर्यवेक्षकौ। दुबई एक्सपो इत्येतस्मिन् प्रदर्शन्यां भारतीय मण्डपे सुमहान् सम्मर्दः दरीदृश्यते। अशेष जगतः जनाः तत्र सम्प्राप्नुवन्ति। सूचना प्रसारण सचिवः अपूर्व चन्द्रा अरबस्य बृहत्तमं दृश्य श्रव्य जालेषु अन्यतम MBC स्टूडियो इत्यत्र गतवान्। रूसदेशः यूक्रेन देशीयं सैन्यबलं पूर्वी विमानपत्तनयुते मारियुपोल इत्यत्र आत्मसमर्पणं कर्तुम् आह्वानं कृतवत्। प्रत्युत्तरे यूक्रेनस्य उपप्रधानमन्त्री उक्तवान् यत् न खलु आत्मसमर्पणस्य प्रश्नः। प्रायः 4 लाख संख्याकाः जनाः मारियुपोल इत्यत्र सप्ताहद्वयात् सङ्कटापन्नाः। आवश्यकवस्तूनामपि नैयून्यम्। ऑल इंडिया बैडमिंटन स्पर्धा श्रृंखलायां भारतीयः क्रीडकः पुरुषैकल निर्णायक चक्रे उपविजेतृरूपेण स्वीयाभियानं समापयत्। निर्णायक चक्रे डेन्मार्क देशीयः एनं पराजयत्। प्रतिष्ठित श्रृंखलायां पदक विजेतृषु चतुर्थः क्रीडकः संवृत्तः असौ। अभिवादये, अहमस्मि संजय दत्त सतीः। अत्र भवताम् अत्र भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे अस्मिन्। अथ वार्ताः। प्रधानमंत्री नरेंद्र मोदी ऑस्ट्रेलियायाः प्रधानमंत्री स्कॉट मॉरिसनः च अद्य द्वितीय भारत ऑस्ट्रेलिया प्रातिभासिक शिखर सम्मेलने सहभागं करिष्यतः। विदेश मन्त्रालयस्य वक्तव्यानुसारि एतत् शिखर सम्मेलनं 2020-तमे वर्षे जून मासस्य 4 दिनाङ्के आयोजितस्य ऐतिहासिकस्य प्रथमस्य आभासीय शिखर सम्मेलनस्य अनन्तरं पुनः इदानीम् आयोज्यते। एतस्मिन् उपवेशने उभौ नेतारौ व्यापक सामरिक सहभागिता सम्बद्धायाः प्रगतेः समीक्षां करिष्यतः। एतेन भारत ऑस्ट्रेलिया देशयोः विभिन्न क्षेत्रेषु नवाचार सहयोग मार्गाः प्रशस्ताः भविष्यन्ति। आशा अस्ति यत् उभौ नेतारौ व्यापक महत्वपूर्ण खनन प्रवासन संचार शिक्षादिषु विभिन्नेषु क्षेत्रेषु सहयोगवर्धनाय प्रतिबद्धतां व्यक्तीकरिष्यन्ति। अपि च अत्र पारस्परिक हिताय क्षेत्रीयेषु अन्ताराष्ट्रियेषु च विषयेषु विचार विनिमयः भविष्यति इत्यपि अनुमीयते। विदेश मंत्री डॉक्टर सुब्रमण्यम जयशंकरः रविवासरे नवदिल्ल्याम् ऑस्ट्रिया देशस्य विदेशमन्त्रिणा अलेक्जेंडर सालेनबर्गेण सह उपवेशनम् अकारयत्। उभयोः मन्त्रिणोः मध्ये द्विपाक्षिकान् सम्बन्धान् भूयः अपि सुदृढान् कर्तुं विस्तरतः विचारणा जाता। श्री सालेनबर्गः भारतस्य 3 दिवसीयाधिकारिक यात्रा प्रसंगे सम्प्रति अत्र सम्प्राप्तः अस्ति। इस्राएल देशीयः प्रधानमंत्री नफ्ताली बेनेटः अप्रैल मासस्य आरंभे भारतम् आगमिष्यति। प्रधानमन्त्रिणा नरेंद्र मोदिना आमन्त्रितः श्री बेनेटः भारतस्य स्वीयां प्रथमाम् आधिकारिक यात्रां करिष्यति। एषा सूचना इस्राएलस्य प्रधानमंत्री कार्यालयेन दत्ता। अपरतः इस्राएलस्य प्रधानमंत्री ट्वीट सन्देशमाध्यमेन उक्तवान् यत् मम मित्रेण भारतस्य प्रधानमन्त्रिणा नरेंद्र मोदिना आमन्त्रितः अहं भारतस्य स्वीयां प्रथमाम् आधिकारिक यात्राम् अभिलक्ष्य प्रसन्नताम् अनुभवामि इति।
राष्ट्रपतिः रामनाथ कोविन्दः अद्य राष्ट्रपतिभवने आयोजिते समारोहे पद्मपुरस्कारान् प्रदास्यति। ध्यानास्पदमस्ति यत् एतस्मिन् वर्षे 28,100 पद्मपुरस्काराः प्रदास्यन्ते। अत्र सूच्यां 4 पद्मविभूषणानि, 17 पद्मभूषणानि, 7,100 च पद्मश्री पुरस्काराः समाविशन्ति। एतस्मिन् वर्षे 34 महिलाः पद्मपुरस्कारान् प्राप्स्यन्ति। अपि च 13 जनेभ्यः एते पुरस्काराः मरणोपरान्तं प्रदास्यन्ते, यत्र पूर्वरक्षाकर्मी प्रमुखस्य जनरल विपिन रावतस्य नाम अन्यतमम् अस्ति। उत्तरप्रदेशे मार्च मासस्य 25 दिनाङ्के योगी आदित्यनाथः मुख्यमन्त्रिपदाय शपथं ग्रहीष्यति। अपरतः मणिपुरे एन बीरेन सिंहः विधायकदलस्य नेतृत्वेन चितः। अत्रान्तरे विधानसभा निर्वाचनेषु विजयानन्तरम् अद्य भाजपादलेन उत्तराखण्ड गोवा राज्ययोः विधायकदलीयम् उपवेशनम् अकार्यते। अत्र उभयोः राज्ययोः मुख्यमन्त्रिणोः नामोद्घोषणा भविष्यति। उत्तराखण्डे रक्षामन्त्री राजनाथ सिंहः मीनाक्षी लेखी च पर्यवेक्षकत्वेन स्थास्यतः। गोवायां केन्द्रीयः मन्त्री नरेन्द्र सिंह तोमरः एल मुरुगनः च पर्यवेक्षकौ भविष्यतः इति। शीतलहर्यानन्तरम् उष्णतायाः प्रारम्भिकेषु दिनेषु उष्णतापमानेन किञ्चित् काठिन्यं समुपजातम् अस्ति। पश्चिमराजस्थान गुजरात विदर्भ चेत्यादि क्षेत्रेषु गत 3-4 दिवसेभ्यः प्रवर्तिते आतपप्रकोपे किञ्चित् नैयून्यं दरीदृष्टम्। ऋतुविज्ञान विभागः कथयति यत् पश्चिम मध्यप्रदेशे अधुनापि आतपप्रकोपः यथावस्थं स्थास्यति। अपरतः राष्ट्रीय राजधानी क्षेत्रे तापमानं सामान्यतः 5 डिग्रीमितम् अधिकम् अस्ति। यद्यपि दिल्ल्यां साम्प्रतं यावत् उष्णतावेगः नैव प्रतीयते। ऋतुविज्ञान विभागः अकथयत् यत् आगामि 2-3 दिवसेषु तापमानं नैयून्यं यास्यति इति। पिछले जो 4 से 5 दिन हीट वेव जो है पश्चिमी राजस्थान, पश्चिम मध्य प्रदेश, गुजरात का 1-2 जगह पर और विदर्भ में चल रहा था, लेकिन लास्ट 24 आवर्स जो है वो रिड्यूस हुआ है। ठीक है, गुजरात में तो काफ़ी कम हो गया। बाकी जो विदर्भ और मराठवाड़ा वो 40-39 चल रहा है, लेकिन कम हुआ है। नागपुर और अकोला बहुत सारा, और पश्चिम मध्य प्रदेश में थोड़ा रहेगा, कल भी रहेगा। लेकिन ओवरऑल जो है तापमान जो चढ़ा था वो कम हो रहा है। जैसे बाड़मेर वगैरह 43 चला गया था, वही 41-40 आ गया। बाकी दिल्ली का बात, राष्ट्रीय राजधानी में क्या है, पिछले 15-20 दिन में बारिश नहीं हुआ। दिल्ली और जो हरियाणा का जो NCR हमारा रीजन है, नोएडा, गुरुग्राम सब, तो इसलिए तापमान जो है साधारण से 5 से 6 डिग्री ज़्यादा हुआ था। जैसे 36-37 वो रिपोर्ट हो रहा था। लेकिन पिछले 2 दिन में जो है हमारा पूर्वी हवा के वजह से थोड़ा नमी ज़्यादा आया, जो ह्यूमिडिटी बोलते हैं, इसलिए थोड़ा अनकम्फर्टेबल है। लेकिन लू नहीं चला। अभी आज जो है शायद ये सीजन का हाईएस्ट है, 38 डिग्री कुछ रिपोर्ट हुआ है, और कोई स्टेशन में भी दिल्ली के आसपास 39 रिपोर्ट हुआ है। ठीक है, सो ये 24 आवर्स रहेगा। अत्रान्तरे ऋतुविज्ञान विभागः कथयति यत् अंडमान निकोबार द्वीपसमूहे चक्रवातकारणेन सोमवासरे तीव्रवायुवेगः अतिवृष्टिश्च सम्भाव्यते। मत्स्यजीविनः अपि सामुद्रिकस्थलात् पृथक् स्थातुं सञ्चेतिताः। सममेव स्थानीयनिवासिभ्यः पर्यटकेभ्यश्च गृहे स्थातुं सञ्चेतना प्रसारिता। यद्यपि अस्य चक्रवातस्य प्रभावः ओडिशा आन्ध्रप्रदेशयोः तटवर्तिक्षेत्रेषु नैव भविष्यति इति। दुबई एक्सपो इत्येतस्मिन् प्रदर्शन्यां भारतीयमण्डपे सुमहान् सम्मर्दः दृश्यते। अस्माकं देशस्य मण्डपः आकर्षणकेन्द्रमस्ति। अशेषजगतः जनाः तत्र सम्प्राप्नुवन्ति इति। तत्रान्तरे सूचनाप्रसारणसचिवः अपूर्वचन्द्रा अरबस्य बृहत्तमदृश्यश्रव्यजालेषु अन्यतमं MBC स्टूडियो इत्यत्र गतवान्। सचिवेन भारतीयसञ्चारतन्त्रस्य MBC सञ्जालस्य च मध्ये सहयोगवर्धनाय बलं दत्तम् इति। MBC is the largest Middle East broadcaster. It operates in 15 countries in the Middle East. They are producing content in Arabic.
and they are running 16 channels. And interesting thing is that one of the channels which they are running is called MBC Bollywood. So there they are dubbing the Bollywood content, our serials from India as well as movies into Arabic and broadcasting them, and it is a very successful channel. And they are looking for more collaboration for content with India so that our Indian stories can be made with Arabic actors in the Middle East. प्रदर्शिन्यां श्रीचन्द्रा AR रहमानस्य फिरदौस स्टूडियो इत्यत्र अपि गतवान्. The permanent studio, it will remain here even after the expo is over, and Mr. Rahman is actually a national treasure for us, and I think in the Middle East also everybody is a fan of him, and everybody would like to benefit from his talents, and this particular studio is a testament to his talent, where his talent has been recognized in the Middle East also, and they have given him this permanent facility to create music. तत्रैव दूरदर्शनस्य महानिदेशकः दृश्यश्रव्य प्रसारण सम्बद्धोपवेशने सहभागितां कृतवान्. रूस यूक्रेनयोर्मध्ये प्रवर्तमानयुद्धस्य 25तमे दिवसे नूतनं चिन्तास्पदं वृत्तम्. एकतः यूक्रेन रूसयोर्मध्ये शान्तिवार्ताक्रमः प्रवर्तते, अपरतः रूसदेशेन हाइपरसोनिक इति प्रक्षेप्यास्त्रस्य प्रयोगेन वैश्विकराष्ट्राणां समक्षे नूतनाः प्रश्नाः समुत्थापिताः. रूसदेशः अनवरतं द्वितीये दिवसे किञ्झाल प्रक्षेप्यास्त्रस्य प्रयोगम् अकरोत्. रूसस्य रणनीतौ अभूतपूर्वपरिवर्तनम् इदम्. रूसदेशः यूक्रेन द्वितीयं सैन्यबलं पूर्वी विमानपत्तनयुते मारियोपोल इत्यत्र आत्मसमर्पणं कर्तुम् आह्वानं कृतवत्. प्रत्युत्तरे यूक्रेनस्य उपप्रधानमन्त्री उक्तवान् यत् न खलु आत्मसमर्पणस्य प्रश्नः. प्रायः 4 लक्षसंख्याकाः जनाः मारियोपोल इत्यत्र सप्ताहद्वयात् सङ्कटापन्नाः. आवश्यकवस्तूनामपि नैयून्यं तत्र दृश्यते. अखिल इंग्लैंड बैडमिंटन प्रतियोगितायां भारतीयः ख्यातनामा क्रीडकः उपविजेतृरूपेण इतिहासं व्यरचयत्. असौ एतादृशं प्रतिष्ठितपदकविजेतृषु चतुर्थः बैडमिंटन क्रीडकः संवृत्तः. निर्णायकचक्रे ओलंपिक पदकविजेता डेन्मार्क देशीयः विक्टर एक्सेल्सन इत्येनं पराजयत्. विक्टर एक्सेल्सन 21-10, 21-15 इत्येतत् अन्तरालेन स्पर्धाम् इमां विजितवान्. एतद्वार्ता संस्करणम् अधुना सम्पद्यते. अभिनववार्ताभिः साकं पुनः उपस्थास्यामः. भूयात् तावत् शुभं मङ्गलम्.